श्री गुरुभ्यो नमः। माया कल्पितमात्रता मुखं वृषाद्वैत प्रपञ्चाश्रयः सत्यज्ञान सुखात्मक श्रुति शिखोत्थाखण्डधी गोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। दृश्यत्व हेतु निरूपणे भामतीकाराणां पक्षमादाय सिद्धांत निरूपणं प्रवर्तमानमस्ति। तेषां पक्षश्च ज्ञातः अस्माभिः। उपहितं ब्रह्मैव दृश्यं तच्च मिथ्यैव, उपहितत्वेन रूपेण मिथ्यैव, यद्यपि उपाधेर मिथ्यात्वेपि उपहितस्य मिथ्यात्वं वक्तव्यमिति नास्ति, तथापि भामतीकारैः किमर्थम् उपहितस्य मिथ्यात्वम् उच्यते इत्युक्ते, उपाधिः किं करोति, भेदव्यवहारं प्रयोजयति न वा, भेदकत्वमस्ति उपाधेः, तर्हि भिन्नत्वेन व्यवह्रियमाणत्वे सति मिथ्यात्वं यदि नोच्येत तर्हि अद्वैतभङ्गो भवति इति कृत्वा उपहितस्य मिथ्यात्वं वक्तव्यम् आपतति, उच्यते च। एवञ्च अज्ञानोपहितं ब्रह्म उपहितं ब्रह्मैव, विज्ञानोपहितं ब्रह्मापि उपहितं ब्रह्मैव, सर्वं सर्वोपि व्यवहारः उपहितब्रह्मादाय प्रवर्तमानः अस्ति। शुद्धं ब्रह्म अज्ञानेनापि न स्पृश्यते, ज्ञानेनापि न स्पृश्यते। न स्पृश्यते इत्युक्ते न विषयीक्रियते। शास्त्रप्रमाणपरीक्षणमपि किमर्थम् उपयुज्यते इत्युक्ते ब्रह्मज्ञानायैव, परन्तु उपहितब्रह्मज्ञानाय। उपहिते ब्रह्मणि ज्ञाते, उपहिते ब्रह्मणि विद्यमानम् अज्ञानं निवर्तते, तदेव मोक्षसाधनम् इति। शुद्धं ब्रह्म स्वप्रकाशं नैव शास्त्रेण निरूपणीयमस्ति, तत्र निवर्त्यम् अज्ञानं नास्ति। अज्ञाननिवृत्त्यर्थं खलु शास्त्रेण इत्युक्ते प्रमाणव्यापारः, तदर्थमेव अपेक्षते। तत्र प्रमाणव्यापारः शुद्धे ब्रह्मणि नापेक्षते इति रीत्या भामतीकारमतं प्रवृत्तम् अस्ति। तत्र इदानीम् एका चिन्ता आरब्धा, ब्रह्म ज्ञानम् इत्युक्ते उपहितब्रह्मज्ञानम् इति भवताम् आशयः, अखण्डाकारज्ञानम्, अखण्डाकारवृत्तिः, ब्रह्मज्ञानं, तत्त्वमस्यादिवाक्येन जायमानं ब्रह्मज्ञानम् इत्युक्ते उपहितब्रह्मज्ञानमेव इति स्थितम्। केन उपहितम् इति पृष्टे अन्यः कोऽपि तत्र उपाधिर्नास्ति, ज्ञानमेव उपाधिः, नाम वृत्तिरेव उपाधिः। वृत्त्यैव उपहितं ब्रह्म वृत्तेर्विषयः इति उक्तं भवति इदानीम्। वृत्त्या उपहितं ब्रह्म वृत्तेर्विषयः इति वक्तव्यं चेत् वृत्तेरपि स्वविषयत्वं वक्तव्यम् आपतति। अस्तु उच्यतां स्वविषयत्वम् इत्युक्ते तदपि न शक्यते, यतोहि वृत्तेरुपस्थापकं पदं नास्ति तत्त्वमसि वाक्ये। अयं तु वाक्यजन्यः बोधः खलु वक्तव्यः, वाक्येन तदेव बुध्यते यत् वाक्यघटकपदेन वृत्त्या उपस्थापितम्। तर्हि तत्त्वमसि वाक्यघटकस्य कस्यचित् पदस्य वृत्त्युपस्थापकत्वम् अपेक्षते, वृत्तिजनकत्वमस्तु, वृत्ति उपस्थापकत्वं तु नास्ति, शक्त्या वा लक्षणया वा। कथं तर्हि वृत्तेः ज्ञानविषयत्वं, यदि वृत्तेः ब्रह्मज्ञाने विषयत्वं नास्ति तर्हि कथं वृत्त्युपहितं ब्रह्म
ज्ञानस्य विषयः इति उच्यते इत्येवं रूपेण प्रश्नः स्थितः कथञ्चित् वृत्तेः विषयत्वं स्वीक्रियते चेदपि दोषो भवति यतोहि ब्रह्मज्ञानं ब्रह्ममात्रविषयकं न किन्तु वृत्तिविषयकमपि इति आयाति तर्हि अज्ञाननिवृत्तिरपि न स्यात् इत्येवं पर्यन्तं विचारितम् अस्माभिः तस्य खण्डनं कृत्वा समाधानं वक्तव्यम् इति चेन्न वृत्तेः शाब्दवृत्तौ अभासमानायाः एव उपधायकत्वाभ्युपगमात् इति समाधानं वृत्तिः ब्रह्मज्ञाने उपाधिः अथवा ब्रह्मणः उपाधिः इत्युक्ते तन्निरूपणाय वृत्तेर्ज्ञानविषयत्वं नापेक्षते किन्तु सत्तामात्रेण सह उपाधिर्भवति ज्ञानविषयत्वं विनापि वृत्तेरुपाधित्वं भवति इत्युक्ते ब्रह्मज्ञाने वृत्तिरपि विषयः इति अस्माभिर्नोच्यते किन्तु ब्रह्मज्ञानं नाम वृत्तिरेव ब्रह्मज्ञानम् इत्युक्ते अखण्डाकारवृत्तिरेव इति कृत्वा ब्रह्मज्ञानकाले वृत्तिरस्ति ब्रह्मैव ज्ञानस्य विषयः न तु ज्ञानस्य नाम वृत्तेः ब्रह्मैव वृत्तेर्विषयः न तु वृत्तिरपि परन्तु तावतापि वृत्तेः उपधायकत्वं सम्भवति उपधायकत्वं नाम उपाधित्वम् इत्यर्थः उपाधित्वं ब्रह्मणि वृत्तेः उपाधित्वं सम्भवति विद्यमानतामात्रेण न तु विषयतया इति अर्थः शाब्दवृत्तौ अभासमानायाः एव उपधायकत्वाङ्गीकारात् शाब्दवृत्तिः इत्युक्ते तत्त्वमस्यादिवाक्यजन्या या अखण्डाकारवृत्तिः ब्रह्मज्ञानं तस्मिन् ब्रह्मज्ञाने अविषयीभूतायाः एव वृत्तेः वस्तुतो विद्यमानतामात्रेण तस्मिन् समये विद्यमानतामात्रेण उपाधित्वम् उपधायकत्वं निरूप्यते तदुक्तं कल्पतरुकृद्भिः शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः स्वस्वेतरोपाधिनिवृत्तिहेतुरुदयते स्वस्याप्युपाधित्वाविशेषात् एवञ्च न अनुपहितस्य विषयता वृत्त्युपरागोत्रसत्तया उपयुज्यते न भाष्यतया विषयकोटिप्रवेशेन इति कल्पतरुकारैः स्पष्टतया उक्तं किमुक्तं वृत्त्युपरागः तदेव अस्माकम् इदानीम् अपेक्षते वृत्त्युपरागः अत्र सत्तया उपयुज्यते न तु भाष्यतया विषयकोटिप्रवेशेन इत्युक्ते कोऽर्थः उपहितं ब्रह्म वृत्त्युपहितं ब्रह्म ब्रह्मज्ञानस्य विषयः इति भामतीकारैरुच्यते इत्युक्ते वृत्तिरपि विषयः ब्रह्मापि विषयः इति न ब्रह्मैव विषयः ब्रह्ममात्रविषयिणी एव सा वृत्तिः तर्हि वृत्त्युपहितं ब्रह्मविषयः इति कथं वृत्तेर्विषयत्वम् इति नास्ति तत्र उक्तं वृत्त्युपरागः अत्र सत्तया उपयुज्यते वृत्तिस्तत्र वर्तते इत्येतावन्मात्रेण वृत्त्युपहितं ब्रह्मविषयः इत्युक्तं न तु भाष्यतया विषयकोटिप्रवेशेन विषयत्वं वृत्तेरस्ति इति आशयो न इति कल्पतरुकारैरुक्तम् तदुक्तं कल्पतरुकृद्भिः शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः स्वस्वेतरोपाधिनिवृत्तिहेतुरुदयते इति आद्यं वाक्यं शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः अनेन किं ज्ञातं वृत्तेर्विषयस्तु ब्रह्मैव ननु कल्पतरुकारैः शुद्धं ब्रह्म इत्युच्यते कोऽर्थः इत्युक्ते शुद्धं ब्रह्म इति कथनेन उपहितं न इति तात्पर्यं न यतोहि तैरेव अग्रे उक्तम् एवञ्च न अनुपहितस्य विषयता इति कल्पतरुकारैरेव उक्तम् एवञ्च शुद्धम् इति कथनेन ते तैः किं विवक्षितम् अन्यत् तत्र विषयो नास्ति न इत्यर्थः ब्रह्मैव विषयः अखण्डाकारवृत्तेः ब्रह्मैव विषयः एवञ्च पश्यन्तु विवरणकारमते ब्रह्मज्ञानं शुद्धब्रह्मविषयकम् भामतीकारमते तु उपहितब्रह्मविषयकम् इति भेदः उच्यते तावता किं भामतीकारमते ब्रह्मापेक्षया अन्यः कोऽपि विषयः इत्यर्थो न ब्रह्मैव विषयः अन्यः कोऽपि विषयो न परन्तु तद् उपहितं ब्रह्म इति कुतः तैः उच्यते इत्युक्ते वृत्त्या विषयीक्रियते इत्येतावन्मात्रेण उपहितम् इत्युच्यते न तु वृत्तिरपि विषयः इति कृत्वा
एवञ्च शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः इत्यत्र शुद्धत्वं अन्य अनिरूपितत्वं अन्य अनिरूपित विषयतां शून्यत्वं शुद्धत्वं ब्रह्मणि ब्रह्मा यदा अखण्डाकारवृत्तेर् विषयो भवति तर्हि ब्रह्मनिष्ठा विषयता किञ्चित् अन्यनिरूपिता विषयता न भवति ब्रह्मैव विषयः इत्यर्थः यदि किञ्चित् अन्यदपि तत्र विषयः तर्हि किं स्यात् ब्रह्म प्रति तद् विशेषणं वा स्यात् विशेष्यं वा स्यात् ब्रह्मज्ञाने ब्रह्मापेक्षया यदि अन्यत् किञ्चित् पदार्थान्तरं विषयः स्यात् तर्हि तत् तस्मिन् ज्ञाने विशेष्यं वा विशेषणं वा स्यात् यदि तत् पदार्थान्तरं विशेष्यं भवति तर्हि तन्निष्ठविशेष्यतानिरूपितविशेषणता ब्रह्मणि आयाति यदि तत् विशेषणं भवति तर्हि तन्निष्ठविशेषणतानिरूपितविशेष्यता ब्रह्मणि आयाति इतोपि अन्या गतिर्नास्ति तस्मात् ब्रह्मैव विषयः इत्यर्थः इत्यभिप्रायेण शुद्धं ब्रह्म इति कल्पतरुकारैरुक्तम् यतः भामत्याः व्याख्यानं तैः क्रियमाणमस्ति तस्मात् भामतीकारमतमेव खलु वक्तव्यम् अतः शुद्धं ब्रह्म इति अस्य अयम् अर्थः वक्तव्यः इतोपि कल्पतरुवाक्यं दृष्ट्वा सन्देहो भवति शुद्धं ब्रह्म इति विषयीकुर्वाणा वृत्तिः इत्यस्ति तत्र इति शब्दबलात् अस्माकं किं प्रतीयते शुद्धं ब्रह्म शुद्धब्रह्मत्वेन रूपेण भासते इति प्रतीतिर्भवति घटः इति ज्ञानम् इत्युक्ते घटत्वप्रकारकघटविशेषकज्ञानम् इति आयाति खलु तद्वत् शुद्धं ब्रह्म इति विषयीकुर्वाणा वृत्तिः इति लेखनं श्रुत्वा अस्माकं किं भाति शुद्धब्रह्मत्वप्रकारकशुद्धब्रह्मविशेष्यकज्ञानम् इति तथा सति निष्प्रकारकं ज्ञानम् इदं न भवति निर्विकल्पकज्ञानं न स्यात् सप्रकारकज्ञानमेव स्यात् तत् नेष्यते एवञ्च पश्यन्तु भामतीकारपक्षेपि उपहितं ब्रह्मविषयः इत्युक्ते ब्रह्मातिरिक्तम् अन्यत् किञ्चित् विषयः इत्यर्थो न सप्रकारकज्ञानं ब्रह्मज्ञानम् इत्यपि न निष्प्रकारकमेव कुत्रापि सन्देहो नास्ति तादृशविषये मतवैलक्षण्यं नास्ति परन्तु कल्पतरुकारः कुतः एवं लिखति इति शङ्का भवति शुद्धं ब्रह्म इति विषयीकुर्वाणा वृत्तिः इति तत्र ब्रह्मानन्दीये उक्तम् इति शब्दः विषयपरिसमाप्तौ इति शब्दः सर्वत्र प्रकारवाचीन कुत्रचित् विषयपरिसमाप्तौ इति शब्दः अस्ति विषयपरिसमाप्तिर्नाम तदन्य अविषयकत्वं सूचयितुम् इति शब्दः प्रयुज्यते आत्मेत्येवोपासीत इति बृहदारण्यकवाक्यस्य व्याख्यानकाले भाष्यकारैरपि इदं स्वीकृतमस्ति आत्मेत्येवोपासीत इत्यत्र इदम् आत्मज्ञानपरं वाक्यम् उपासनापरं वाक्यं न यद्यपि तत्र उपासीत इत्यस्ति तथापि प्रकरणानुसारेण तत् उपासनाविधायकं वाक्यं न किन्तु आत्मज्ञानपरं वाक्यम् आत्मज्ञानञ्च निर्विकल्पकं तैः इष्यते तैः इति न उपनिषदि तथैव ज्ञायते तर्हि शुद्धं ब्रह्म न आत्मेत्येव उपासीत इति शब्दः कथं सङ्गच्छते आत्मत्वप्रकारक उपासनं खलु अत्र उच्यते इति शङ्कायां तथा न इति शब्दः विषयपरिसमाप्तौ इति उक्तं विषयपरिसमाप्तिर्नाम तन्मात्रविषयकत्वम् इत्यर्थः एवञ्च पर्याप्तं शुद्धं ब्रह्म इति विषयीकुर्वाणा वृत्तिः इत्युक्ते ब्रह्ममात्रविषयिणी वृत्तिः इति अन्ततो गत्वा आशयः ब्रह्ममात्रविषयिणी वृत्तिः उदयते कथम् उदयते स्वस्वेतर उपाधिनिवृत्तिहेतुरुदयते स्वेतर उपाधयः स्वमपि तत्र उपाधिः स्वेतरदपि किञ्चित् उपाधिर्भवति अज्ञानं यदा वृत्ति उत्पत्तेः पूर्वं तत्र अज्ञानमस्ति अज्ञानोपहितं ब्रह्म अज्ञानोपहिते ब्रह्मणि खलु वृत्तिर्जायते इदानीं तदा एव खलु अज्ञानं निवर्तते अज्ञानज्ञानयोः समानविषयकत्वं वक्तव्यम् अज्ञानज्ञानयोः समानविषयकत्वं वक्तव्यम् अज्ञानोपहितं ब्रह्म इदानीं ज्ञानेनापि विषयीक्रियते तर्हि समानविषयकत्वम् आयातं निवर्त्यनिवर्तकभावः सङ्गच्छते अज्ञानोपहितब्रह्मविषयिण्या वृत्त्या अज्ञानं निवर्तते इति वक्तव्यम् एवञ्च ये केचन उपाधयः तत्र भवन्तु वृत्तिदशायां तस्य सर्वस्यापि इयं वृत्तिः निवर्तिका भवति स्वेतरस्य सर्वस्य निवर्तिका भवति स्वस्य निवर्तिका भवति वा तदपि भवति अन्यथा वृत्तेर्निवृत्त्यर्थम् अन्या वृत्तिरपेक्षते
तस्याः निवृत्तिर्थम् अन्या वृत्तिरपेक्षते इति अनवस्था भविष्यति। तस्मात् स्वेतरान् सर्वान् उपाधीन् निवर्तयन्ति इयं वृत्तिः स्वमपि निवर्तयति तथा उदयते इत्युक्तम्। शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः स्वस्वेतरोपाधिनिवृत्तिहेतुरुदयते। स्वस्वेतर उपाधिनिवृत्तिहेतुः इयं वृत्तिः उदयते उदेति। कथमेवम् इत्युक्ते स्वस्यापि उपाधित्वाविशेषात् वृत्तिः किं निवर्तयति इत्युक्ते उपाधिं सर्वं निवर्तयति। एवञ्च निवर्त्यतावच्छेदकम् उपाधित्वम् उपाधिर्वा अवश्यं निवर्तयति इत्येव। तर्हि स्वमपि उपाधिः निवर्त्यतावच्छेदको धर्मः स्वस्मिन्नपि अस्ति। निवर्त्यतावच्छेदको धर्मः स्वस्मिन्नपि अस्ति तर्हि स्वात्मानमपि निवर्तयति। एवं सम्भवति यदा अवच्छेदकधर्मः स्वसाधारणः तर्हि स्वसाधारण्येन कार्यं करोति। एते खलु उदाहरणमुच्यते शब्दः इति शब्दः शब्दः इति शब्दस्य स्वमपि अर्थः खलु। शब्दः इति शब्दस्य के अर्थाः? ये ये शब्दाः भवन्ति ते सर्वेपि शब्दशब्दस्य अर्थाः स्वमपि अर्थाः यतोहि सोपि शब्दः। एवञ्च शब्दशब्दस्य वाच्यतावच्छेदकं शब्दत्वं शक्यतावच्छेदकं शब्दत्वं शब्दत्वं स्वस्मिन्नपि अस्ति। इत्युक्ते शक्ततावच्छेदकं शक्यतावच्छेदकञ्च एकमेव जातं। तस्मात् शब्दशब्दः स्वात्मानमपि उपस्थापयति स्वात्मानमिति स्वमपि उपस्थापयति शक्यतावच्छेदकस्य स्वसाधारण्यात्। तद्वदेव अत्रापि स्वस्वेतरनिवृत्तिहेतुरुदयते स्वस्यापि उपाधित्वाविशेषात्। एवञ्च न अनुपहितस्य विषयता। अनुपहितं ब्रह्म वृत्तेर्विषयो न भवति यतः वृत्तेर्विषयश्चेत् वृत्त्या उपहितमेव वृत्तेर्विषयो भवति। एवञ्च न अनुपहितस्य विषयता वृत्त्युपरागोत्र सत्तया उपयुज्यते न तु भाष्यतया विषयकोटिप्रवेशेन इति। अयमाशयः यथा अज्ञानोपहितस्य साक्षित्वेपि न अज्ञानं साक्षिकोटौ प्रविशति जडत्वात् किन्तु साक्ष्यकोटावेव इति एकम् उदाहरणं दीयते। पश्यन्तु साक्षी नाम कः? साक्षी नाम कः इति पृष्टे वेदान्तिनः वदन्ति अज्ञानोपहितं चैतन्यं साक्षी इति वदन्ति। अज्ञानोपहितं चैतन्यं साक्षी। तर्हि अज्ञानोपहितचैतन्यं चेत् अज्ञानं तत्र अज्ञानं साक्षिकोटौ प्रविशति वा? इत्युक्ते अज्ञाने साक्षित्वमस्ति वा? अज्ञानोपहितचैतन्यं साक्षि साक्षित्वं कुत्र अस्ति? चैतन्ये एव न अज्ञाने। तर्हि अज्ञानोपहितचैतन्यं साक्षी इति कथम् उच्यते? इत्युक्ते अत एव उपाधित्वव्यवहारः साक्षिणः। साक्षित्वं तत्र नास्ति, इदमेव कार्यानन्वयित्वम् इत्युच्यते। कर्णशष्कुल्यवच्छिन्नं नभः श्रोत्रं परिभाषायाम् उदाहृतं। कर्णशष्कुल्यवच्छिन्नं नभः श्रोत्रम् इत्यत्र श्रोत्रत्वं कुत्र अस्ति? श्रोत्रत्वं नभस्यैव अस्ति न तु कर्णशष्कुल्यां। तर्हि कर्णशष्कुल्यवच्छिन्नं नभः श्रोत्रम् इत्युक्तं सत्यं, तथापि श्रोत्रत्वं नभस्यैव। कीदृशे नभसि? कर्णशष्कुल्यवच्छिन्ने नभसि। कर्णशष्कुल्यां श्रोत्रत्वं नास्ति, तर्हि कर्णशष्कुल्यः किं तत्र कार्यम्? इत्युक्ते सत्तामात्रेण उपयुज्यते कर्णशष्कुली, तत्र अपेक्षते तावदेव, श्रोत्रत्वस्य आश्रयो न भवति। एवमेव साक्षित्वं कुत्र अस्ति? अज्ञानोपहितचैतन्ये इत्युच्यते। इत्युक्ते चैतन्येऽप्यस्ति अज्ञानेऽप्यस्ति व्यासज्यवृत्तिः इति न, चैतन्ये एव अस्ति तद् साक्षित्वं, चैतन्यमेव साक्षी। तर्हि केवलचैतन्यं वा? इत्युक्ते तथा न, घटावच्छिन्नचैतन्यं पटावच्छिन्नचैतन्यम् एवं न, अज्ञानावच्छिन्नचैतन्यम् इति अज्ञानं तत्र उपाधित्वेन उच्यते। अत एव विशेषणत्व उपाधित्वयोर्भेदश्च उक्तः। यदा विशेषणविधया निवेश्यते तर्हि उभयत्रापि तदस्ति इति वक्तव्यम्। नीलो घटः अनित्यः इत्युक्ते अनित्यत्वं घटे एव न, नैल्येऽपि अस्ति अनित्यत्वं। तदानीम् नैल्यं तत्र विशेषणं। नीलो घटः, नीलं घटं पश्यामि इत्यत्र नैल्यं विशेषणं।
नीलम घटम स्पृशामि इत्यत्र नैल्यम उपाधि कुतः स्पर्शन ज्ञाने नैल्यम विषयो न केवलम व्यावृत्यर्थम उपयुज्यते व्यावर्तकत्वमेव केवलमस्ति न तो कार्यान्वयित्वम् इति एतत् सर्वं परिभाषादिषु स्पष्टम् तदेव अत्र स्मार्यते तदेव स्मार्यते इति न एतैः परिभाषा ग्रन्थाः न दृष्टाः तत्रापि अयं विषयः अस्ति इति अस्माभिः स्मर्यते तदेव उक्तं यथा अज्ञानोपहितस्य साक्षित्वेपि न अज्ञानं साक्षिकोटौ प्रविशति यद्यपि अज्ञानोपहितस्यैव चैतन्यस्य साक्षित्वं परन्तु अज्ञानं साक्षिकोटौ न प्रविशति इत्यस्य अर्थः साक्षित्वम् अज्ञाने नास्ति चैतन्ये एव एवञ्च तुल्यरीत्या दार्ष्टान्तिके कथं योजनीयं वृत्त्युपहितं ब्रह्म विषयः इत्युक्ते विषयत्वं वृत्तौ नास्ति ब्रह्मण्येव वृत्तिस्तत्र उपाधिः तुल्यं दृष्टान्तम् उक्तवान् नाज्ञानं साक्षिकोटौ प्रविशति कुतः जडत्वात् साक्षित्वं विषयावभासकत्वं किं नाम साक्षित्वं विषयावभासकत्वं वक्तव्यं विषयावभासकत्वं जडे नास्ति अतः जडे चैतन्ये च व्यासज्यवृत्ति साक्षित्वम् इति न वक्तव्यं किन्तु साक्ष्यकोटावेव साक्ष्यकोटिः इत्युक्ते साक्षिभाष्यं साक्ष्यम् अज्ञानस्यापि साक्षित्वं नास्ति किन्तु साक्षिभाष्यत्वमेव अस्ति किन्तु साक्ष्यकोटावेव एवं वृत्त्युपहितस्य विषयत्वेपि न वृत्तिर्विषयकोटौ प्रविशति कुतः स्वस्याः स्वविषयत्वानुपपत्तेः वृत्तेः वृत्तिः विषयो न भवति किन्तु स्वयम् अविषयोऽपि चैतन्यस्य विषयतां सम्पादयति इति न काप्युपपत्तिः स्वयम् अविषयोऽपि वृत्तिः चैतन्यस्य स्वनिरूपितविषयतां सम्पादयति वृत्तिनिरूपितं विषयत्वं चैतन्ये भवति न तु वृत्तौ वृत्तिस्तु तत्र विद्यमानतामात्रेण उपयुज्यते एतेन ज्ञानाज्ञानयोरेकविषयत्वं व्याख्यातम् वृत्तेः वृत्तिविषयकत्वं यदि स्यात् इत्युक्ते पश्यन्तु ज्ञानाज्ञानयोरेकविषयत्वम् एतेन व्याख्यानमिति कथनेन किं भवति यद्येवं नोच्येत तर्हि ज्ञानाज्ञानयोरेकविषयत्वं न स्यादिति आपत्तिर्वक्तव्या खलु तदेव न स्यात् कुतः अज्ञानस्य कः विषयः अज्ञानोपहितं विषयः इदानीम् अज्ञानोपहितं ब्रह्मविषयः अज्ञानोपहितं ब्रह्म अज्ञानस्य विषयः वृत्तेः कः विषयः इत्युक्ते वृत्तिरपि विषयः इति यदा उच्यते तर्हि ब्रह्मापेक्षया अधिकं विषयीकृतं वृत्त्या तर्हि समानविषयकत्वं नास्ति अज्ञानस्य विषयापेक्षया अधिकं वृत्तेर्विषयो जायते वृत्तेः ब्रह्मापि विषयः वृत्तिरपि विषयः स्वमपि विषयश्चेत् अज्ञानविषयसमानविषयकत्वं नास्ति अधिकविषयकत्वम् आगतम् इति कृत्वा निवर्त्यनिवर्तकभावः अत्र प्रकृते विवक्षितो न स्यात् अत्र तु समानविषयकत्वं नाम समानविषयकत्वमेव अपेक्षते अन्यथा अत्र निवर्त्यनिवर्तकभावो न घटयितुं शक्यते तस्मात् एवमेव व्याख्यानं कर्तव्यम् इति एतेन ज्ञानाज्ञानयोरेकविषयत्वं व्याख्यातम् अज्ञानमपि हि स्व उपधानदशायामेव ब्रह्मविषयीकरोति अज्ञानं कदा ब्रह्मविषयीकरोति स्वं यदा वर्तते तदा खलु अज्ञानं नष्टं चेदनन्तरं ब्रह्मविषयीकरोति वा न भवति अतः स्व उपधानदशायाम् उपाधित्वेन रूपेण स्वस्य विद्यमानतादशायाम् इत्यर्थः अज्ञानं ब्रह्मविषयीकरोति स्व अनुपाधानदशायां स्वस्यैव अभावात् करि कथं विषयीकरोति तावदेव तथा च ज्ञानाज्ञानयोरुभयोरपि उपाध्यविषयकत्वे सत्युपहितविषयकत्वात् समानविषयकत्वम् अस्त्येव उपाध्यविषयकत्वे सति उपहितविषयकत्वम् अत्र समानविषयकत्वं अज्ञानस्यापि विषयः अज्ञान उपहितं ब्रह्मैव न तु अन्योपहितम् उपाधि कोऽपि न विषयः अज्ञानं तत्र विषयो न अज्ञानस्यापि अज्ञानं विषयो न अज्ञानस्यापि अज्ञानं न विषयः किन्तु ब्रह्मैव विषयः वृत्तेरपि वृत्तिर्न विषयः किन्तु ब्रह्मैव विषयः इत्येवम् उपहितब्रह्मविषयकत्वम् आगतं ज्ञानाज्ञानयोरुभयोरपि उपाध्यविषयकत्वे सति उपहितविषयकत्वात् समानविषयकत्वम् अस्त्येव
एतेन उपाधि विषय ज्ञानानां अज्ञान अनिवर्तकत्वं व्याख्यातम् इति। यानि ब्रह्मज्ञानानि उपाधि विषयकाणि भवन्ति सर्वाणि ब्रह्मज्ञानानि सर्वाण्यपि ज्ञानानि ब्रह्मज्ञानान्येव खलु पूर्वमेव उक्तं सर्वमपि ज्ञानं ब्रह्मज्ञानमेव। कश्चित् उपाधिर्भवति तावदेव घटज्ञानं घटज्ञानमपि ब्रह्मज्ञानमेव। कथं कथम् इत्युक्ते सद्रूपेण भासमानं वस्तु ब्रह्मैव परन्तु तत्र घटः उपाधिः पटज्ञाने पटः उपाधिः। एवं रीत्या संसारे यानि यानि ज्ञानानि भवन्ति तत्र सर्वत्रापि कश्चित् अन्यः उपाधिरस्ति इति कृत्वा उपाधिविषयकं ब्रह्मज्ञानं तत् इति कृत्वा अज्ञाननिवर्तकं नास्ति। एतेन उपाधिविषयकज्ञानानाम् उपाधिविषयज्ञानानाम् इत्युक्ते उपाधिविषयकज्ञानानाम् अज्ञान अनिवर्तकत्वं व्याख्यातम् अज्ञाननिवर्तकत्वं नास्ति इत्येतत् स्पष्टं निरूपितं भवति। अज्ञानस्य उपाध्यविषयकत्वेन समानविषयकत्वाभावात् समानविषयत्वेनैव तयोर्निवर्तनिवर्तकभावात् अज्ञानस्य चैतन्यमात्रविषयकत्वम् अपेक्षते चैतन्यमात्रविषयकत्वम् अपेक्षते। घटज्ञाने चैतन्यमात्रं न विषयः घटोऽपि विषयः तथा न भवेत् न भवेत् इत्युक्ते अज्ञाननिवृत्तिर्न भवति इत्यपि न किञ्चित् अज्ञाननिवृत्तिर्भवति घटावच्छिन्न अज्ञाननिवृत्तिर्भवति। घटावच्छेदेन चैतन्ये तूलाज्ञानं निवर्तते मूलाज्ञानं न निवर्तते इत्यर्थः। मूलाज्ञानं कदा निवर्तते मूलाज्ञानस्य यो विषयः तद्विषयकज्ञानेनैव निवर्तते इत्येतत् सर्वं प्रकरणग्रन्थं ये पठन्ति तेषामेव स्पष्टम् अतः अधिकं नोच्यते। अत्र भामतीकारमतम् एतावता भामतीकारमतानुसारेण निरूपणं समाप्तम्। वस्तुतस्तु इत्यारभ्य विवरणकारमतेन इदानीं दृश्यत्वहेतुः परिष्क्रियते अत्यन्तसुलभं। तत्र वस्तुतस्तु इति आरम्भः कृतः वस्तुतस्तु इति किमर्थम् आरम्भः क्रियते पूर्वोक्ते पक्षे ईषत् अस्वारस्यमस्त्येव किं तद् अस्वारस्यमिति वक्तव्यं यद्यपि भामतीकारमतम् अस्मदाचार्यमतमेव यथाशक्ति समर्थनीयं तथापि तदपेक्षया वरं विवरणकारपक्षः समर्थने सुरक्षितो मार्गः इति वर्तते एव। किं तत्र किञ्चित् क्लेशः भामतीकारमते इत्युक्ते एवं रीत्या वक्तव्यं महता यत्नेन ब्रह्मज्ञानस्य विषय एव न इत्युक्त्वा सर्वम् उपरि गन्तव्यं तत्र उपहितं ब्रह्म आदाय सर्वोपि व्यवहारः वक्तव्यः इति स्थितिरस्ति। अपि च स्वप्रकाशुद्धं स्वप्रकाशम् इत्यादि वाक्यानाम् एवं लक्षणया अर्थः वक्तव्यः इत्यादि अनेके श्रमाः वर्तन्ते। अन्ततो गत्वा ब्रह्मणः निर्धर्मकत्वं संरक्षितुं खलु एतैः एतावान् यत्नः कृतः भामतीकारैः निर्धर्मकत्वम् अदृश्यम् इति श्रुतिरस्ति तर्हि ज्ञानस्य विषयो न भवति इति उक्तं। भवतु ज्ञानस्य विषयो भवतु शास्त्रजन्यज्ञानस्य वृत्तेर्विषयो भवतु इत्युक्ते का क्षतिः चैतन्यस्य विषयो माभूत् चैतन्यात्मकस्य ज्ञानस्य ब्रह्मविषयः इत्युक्ते सर्वस्यापि वेदान्तिनः क्लेश एव तथा केनापि वेदान्तिना नोच्यते। यतोहि चैतन्यविषयत्वं नाम किं चैतन्ये तादात्म्येन अध्यस्तत्वम् इदमेव चैतन्यनिरूपितं विषयत्वं तर्हि ब्रह्म चैतन्यात्मकज्ञानस्य विषयो न इति तु अवश्यं वक्तव्यं। यदि चैतन्यात्मकस्य ज्ञानस्य विषयः स्यात् तर्हि चैतन्ये अध्यस्तत्वं ब्रह्मणो वक्तव्यम् इति कृत्वा तत् मिथ्यात्वम् आपतेत् तथा मास्तु तथा नोच्यते वृत्तेर्विषयः इत्युच्यते तो को दोषः वृत्तेस्तु विषय वृत्तिविषयत्वं नाम आकाराख्यं विषयत्वं वृत्तिनिरूपित आकाराख्यविषयता ब्रह्मणि अस्ति इति कथनेन कोऽपि क्लेशः वस्तुगत्या न प्रष्टव्यः। ब्रह्म ज्ञानविषयो न इति उपनिषत्सु तत्र तत्र उच्यते इत्युक्ते सत्यं तत् सम्यगेव। कुतः ज्ञानम् इत्युक्ते मुख्यं ज्ञानं किं वृत्तिर्वा नास्ति किल मुख्यं ज्ञानम् इत्युक्ते चैतन्यं खलु तस्य विषयो न भवत्येव इत्यभिप्रायेण उपनिषदां वा उपनिषद्वाक्यानाम् आशयः सम्यक् वक्तुं शक्यते। वृत्तिश्च मुख्यं ज्ञानं न गौणं ज्ञानं तन्निरूपितम् आकाराख्यविषयत्वं तत्र अस्तु भोः कः क्लेशः शुद्धे ब्रह्मण्यपि विषयत्वं भवतु इति कथने
तथा कोऽपि श्रमो नास्ति। वृत्तिविषयत्वम् इति धर्मः तत्र कथं भवति शुद्धे ब्रह्मणि? यदि कश्चित् धर्मः तत्र अस्ति तर्हि निर्धर्मकत्वं कथं संरक्षितुं शक्यते इत्युक्ते तत्रापि उत्तरं बहुवारम् उक्तं, निर्धर्मकत्वं नाम समसत्तागधर्मशून्यत्वम् इत्येव अर्थं स्वीकुर्मः। तर्हि वृत्तिविषयत्वं च विषमसत्तागं, व्यावहारिकं वृत्तिविषयत्वं, प्रातिभासिकवृत्तिविषयत्वेन प्रयोजनं नास्ति। व्यावहारिकवृत्तिविषयत्वं ब्रह्मणि अस्ति चेत् कोऽपि निर्धर्मकत्वहानिः इत्यपि न सम्भवति इति सुलभं समाधानम्। किञ्च भामतीकारैरपि इतोपि अग्रे पृष्टं चेत् कश्चन क्लेशः तेषां मते भवति, यतोहि तैः किम् उक्तं शुद्धे ब्रह्मणि वृत्तिविषयत्वं नास्ति इत्युक्तम्। वृत्तिविषयत्वं तर्हि कुत्र अस्ति? वृत्त्युपहिते ब्रह्मणि अस्ति, वृत्त्युपहितं च मिथ्यैव इत्युक्तं। वृत्त्युपहितं ब्रह्म च मिथ्यैव, तथा च मिथ्यात्वाभाववति दृश्यत्वमस्ति इति व्यभिचारो न भवति, यतः मिथ्यैव खलु उपहितं ब्रह्म, भामतीकारैरुक्तं। तर्हि मिथ्या चेत् कुत्रचित् अध्यस्तम् इति वक्तव्यम्? उपहितं ब्रह्म मिथ्या इति भवतां मतं, तर्हि उपहितं ब्रह्म मिथ्या चेत् उपहितं ब्रह्म कुत्रचित् अध्यस्तम् इति वक्तव्यम्। उपहितस्य ब्रह्मणः किम् अधिष्ठानम्? उपहितब्रह्मणः किम् अधिष्ठानम् इत्युक्ते ब्रह्मापेक्षया अन्यत् किञ्चित् अधिष्ठानं न भवति। ब्रह्म उप शुद्धं ब्रह्म इति भवता वक्तव्यं, तत्कथं शुद्धं ब्रह्म इदानीम् अधिष्ठानं जातं चेत् तद् अधिष्ठानत्वोपहितम् इति कृत्वा पुनः अशुद्धमेव? कश्चित् उपाधिः तत्र आगतश्चेत् सः अशुद्धः जातः इति खलु भवताम् आशयः? तर्हि उपहितस्य ब्रह्मणः शुद्धे अध्यस्तत्वं वक्तव्यं। तर्हि शुद्धे किम् आगतम्? उपहितब्रह्मनिरूपितम् अधिष्ठानत्वम् आगतम्। तर्हि इदानीम् उपहितब्रह्मनिरूपित अधिष्ठानत्वोपहितं जातं शुद्धं ब्रह्म, तावता तस्य शुद्धत्वं गतं, भवदीयभाषया शुद्धत्वं गतं, कः तर्हि व्यवहारः भवदीयः इत्युक्ते सत्यम् अत्र तु सोढव्यमेव। तर्हि किं कृतं भामतीकारपक्षे पक्षीयैः? यत्सर्वं भामतीकारैः कण्ठतः उक्तमिति न, तदीय अभिप्रायं श्रुत्वा प्रक्रियां निरूपयन्ति खलु, तदीयैः उक्तम् इति वक्तव्यं। किं कृतं? शुद्धे ब्रह्मणि अन्यः कोऽपि धर्मः न सह्यते, एकः धर्मः सह्यते। किम्? उपहितब्रह्मनिरूपित अधिष्ठानत्व तदस्तु। उपहितब्रह्म प्रति अधिष्ठानं भवति, अन्यत् किमपि न भवति, यतः तत् न भवति इति नोक्तं। ज्ञानस्य विषयो न भवति इति खलु उक्तं, ज्ञानस्य विषयो न भवत्येव। उपहितब्रह्मनिरूपित अधिष्ठानत्वं तत्र भवतु इति अन्ततो गत्वा वक्तव्यम्, अन्यथा उपहितं ब्रह्म कुत्र अध्यस्तम् इति अत्र उत्तरं नास्ति। एवञ्च उपहितब्रह्मणः अधिष्ठानत्वम् अन्ततो गत्वा शुद्धे ब्रह्मणि कल्पनीयमेव त्वया, तर्हि एकः धर्मः स्वीकृतः खलु? अस्तु, एक एव धर्मः स्वीकर्तव्यः लाघवात्, यतोहि निर्धर्मकत्वं यावच्छक्ति रक्षितम् इति सन्तोष्टव्यम् इति स्थितिरागता। तत्र उक्तम् एवं सर्वम् एतावद् उच्यते चेदपि एतावान् श्रमस्तु अस्ति, अन्ततो गत्वा अधिष्ठानत्वरूपो वा धर्मः कश्चन कल्पनीय एव भवति, अन्यनिरूपितम् अधिष्ठानत्वं मास्तु, यतः अन्यत् सर्वम् उपहिते कल्पितम्, इदमेकम् उपहितनिरूपितम्, उपहितमात्रम् उपहितब्रह्ममात्रं शुद्धे कल्पितम् इति वक्तव्यं तु आपतत्येव। तर्हि तं धर्मं सहते शुद्धं ब्रह्म, तथापि स्वस्य शुद्धत्वं परिपाल्यते इत्युक्ते किमर्थं सङ्कोचक्रियते? सर्वोऽपि धर्मः तं धर्मं कथं सहते इति प्रष्टव्यं, व्यावहारिकत्वादिति भवता समाधानं वक्तव्यं। शुद्धं ब्रह्म कथम् उपहिताधिष्ठानत्वं सहते इत्युक्ते उपहित अधिष्ठानत्वस्य व्यावहारिकत्वात्, पारमार्थिकं नास्ति खलु इति। तर्हि व्यावहारिका अन्येपि धर्मा तत्र भवन्तु, का क्षतिः इति विवरणकाराः मन्यन्ते। अतः तैः किमुक्तं? ब्रह्म शुद्धं ब्रह्म, शुद्धस्य ब्रह्मणः वृत्तिविषयत्वं नास्ति इति उक्त्वा समाधानं नोच्यताम्। एवं रूपेण समाधानं मास्तु। तर्हि इदानीं पूर्वपक्षिणां प्रश्नस्तिष्ठति,
का प्रश्न है? मिथ्यात्वाभावति शुद्धे ब्रह्मणि वृत्ति विषयत्वं रूपं दृश्यत्व दृश्यत्वम् अस्ति इति स्थितम्। पूर्वपक्षिणां प्रश्न तिष्ठति इदानीं। भामदीकारैः उक्तरीत्या वृत्ति विषयत्वं तत्र नास्ति एव इति नोच्यते, तैः शुद्धे ब्रह्मण्यपि वृत्ति विषयत्वम् अस्ति मिथ्यात्वं च नास्ति। तर्हि मिथ्यात्वाभावति शुद्धे ब्रह्मणि वृत्ति विषयत्व रूप दृश्यत्व हेतु सत्वाद् व्यभिचारः। तर्हि परिष्क्रियते, एकः परिष्कारः क्रियते। शब्दाजन्य वृत्ति विषयत्वं दृश्यत्वं, दृश्यत्व हेतोः दलं निवेश्यते। शब्द अजन्य वृत्ति विषयत्वं दृश्यत्वं, शब्द अजन्य वृत्ति विषयत्वं। इदानीं शुद्धे ब्रह्मणि वृत्ति विषयत्वं भवति इत्युक्ते का वृत्तिः? चक्षुरिन्द्रियेण शुद्ध ब्रह्म विषयिणी वृत्तिर्भवति वा? न भवति। अनुमानेन भवति वा? न भवति। किन्तु तत्त्वमस्यादि महावाक्यादेव शुद्धब्रह्मविषयिणी वृत्तिर्जायते। एवञ्च शुद्धब्रह्मविषयिणी अखण्डाकारवृत्तिः इत्युक्ते तादृशवृत्तेर्जनकं शब्द एव अस्ति, तत्त्वमस्यादि वाक्यमेव वक्तव्यं। तस्मात् शब्दजन्यैव तत्र वृत्तिः, न तु अन्यप्रमाणजन्या। अतः मया किं क्रियते? शब्द अजन्यवृत्तिविषयत्वं दृश्यत्वम् इति परिष्क्रियते। तथा च ब्रह्मणि शुद्धे ब्रह्मणि न व्यभिचारः। इदानीं मिथ्यात्वाभाववति शुद्धे ब्रह्मणि वृत्तिविषयत्वस्य कथञ्चित् सत्त्वेपि शब्दजन्यवृत्तिविषयत्वमेव वर्तते, न तु शब्दाजन्यवृत्तिविषयत्वम्। अतः शब्दाजन्यवृत्तिविषयत्वं दृश्यत्वम् इति यदा परिष्क्रियते तर्हि शुद्धे ब्रह्मणि दृश्यत्वहेतुर्नास्ति, तस्मात् व्यभिचारो नास्ति इति। इदम् इदानीं दलं निवेशितं खलु? इदं दलं केवलं शुद्धे ब्रह्मणि व्यभिचारवारणायै यैव निवेशनीयम् इत्यपि न, अवश्यम् इदं दलं सर्वेणापि निवेशनीयं, तेन शुद्धे ब्रह्मण्यपि व्यभिचारो वारयितुं शक्यते इति विशेषः। कथमित्युक्ते यदि दृश्यत्वम् इत्यस्य केवलं निवेशनं शब्दाजन्यत्वं यदि विशेषणं न दीयते हेतौ, तर्हि असति व्यभिचारो भवति। तदर्थं भामदीकारेणापि किमपि कर्तव्यमेव, शुद्धं ब्रह्म वृत्तेर्विषयः इति विषयो न इति भामदीकारेण उच्यते। तथापि असद्वर्तते खलु शशशृङ्गं, तद्विषयिणी वृत्तिर्न भवति वा? भवति, काचन वृत्तिः जायते। का वृत्तिर्जायते? शब्दजन्या वृत्तिर्जायते। शशविषाणम् इति उच्यमाने शब्दजन्या काचन वृत्तिः शशविषाणविषयिणी वृत्तिर्जायते। तर्हि शब्दजन्यवृत्तिविषयत्वं शशविषाणादावप्यस्ति इति कृत्वा मिथ्यात्वाभाववति शशविषाणे शब्दजन्यवृत्तिविषयत्वस्य सत्त्वात् पुनः व्यभिचार एव। तं परिहर्तुम् अवश्यं शब्दाजन्यवृत्तिविषयत्वम् इति निवेशनीयमेव, तस्मिश्च निवेशिते ब्रह्मण्यपि व्यभिचारो वारयितुं शक्यते इति आशयः। तदुक्तं वस्तुतस्तु शब्दाजन्यवृत्तिविषयत्वमेव दृश्यत्वम्, अन्यथा शशविषाणं तुच्छम् इत्यादि शब्दजन्यवृत्तिविषये तुच्छे व्यभिचारस्य दुरुद्धरत्वात्, दुरुद्धरत्वं, दुरुद्धरत्वं नाम दुर्निवारणीयत्वं स्यात्, निवारयितुं न शक्यते, वारयितुं न शक्येत। शशविषाणं तुच्छम् इति वाक्यं प्रयुक्तम्, एतद्वाक्यजन्या वृत्तिः शशविषाणविषयिणी वृत्तिः, तद्विषयत्वमेव तत्र अस्ति इति व्यभिचारः स्यात्। एवञ्च सति शुद्धस्य वेदान्तजन्यवृत्तिविषयत्वेऽपि न तत्र व्यभिचारः। वेदान्तवाक्यजन्यवृत्तिविषयत्वं शुद्धे ब्रह्मण्यपि भवतु नाम, तथापि शब्दजन्यवृत्तिविषयत्वमेव आगतं, न तु शब्दाजन्यवृत्तिविषयत्वम् इति कृत्वा शुद्धे ब्रह्मणि व्यभिचारो नास्ति। तुच्छशुद्धयोः शब्दाजन्यवृत्तिविषयत्व अनभ्युपगमात् इति अयम् एकः परिष्कारः। इतः परम् अन्यः परिष्कारः अस्यैव वृत्तिविषयत्वं दृश्यत्वम् इत्यस्यैव सप्रकारकवृत्तिविषयत्वमेव दृश्यत्वं यद्वा, यद्वा इति पूर्वोक्ते पक्षे अस्वारस्यं किमपि नास्ति, एवमेव पक्षान्तरम् उच्यते। एवं वा परिष्क्रियताम् इति सप्रकारकवृत्तिविषयत्वमेव दृश्यत्वम् इति उच्यते। तत्र केचन एवं सङ्गतिं कुर्वन्ति, तुच्छस्यापि अनुमेयत्वमस्ति इति। तुच्छस्य अनुमेयत्वमस्ति, अनुमेयं भवति तुच्छम्
इति तर्हि अनुमानजन्यवृत्तिविषयत्वमेव अपि अत्र उच्चे स्यात्। किम् अन्ते किमुक्तं तुच्छशुद्धयोः, शुद्धं नाम ब्रह्म, तुच्छशुद्धयोः शब्द अजन्यवृत्तिविषयत्व अनभ्युपगमादि इति लिखितं। यदि अभ्युपगम्यते इति मन्यताम् अनुमानजन्यवृत्तिविषयत्वमपि तुच्छे अस्ति इति कश्चित् यदि मन्यते तर्हि तस्य कृते परिष्कारान्तरं दीयते इति। सप्रकारकवृत्तिविषयत्वमेव दृश्यत्वं, सप्रकारकवृत्तिविषयत्वं दृश्यत्वं। ब्रह्मणि शुद्धे ब्रह्मणि नास्ति, यतः शुद्धं ब्रह्म निष्प्रकारकज्ञानस्यैव विषयः। इदानीं घटपटादि प्रतीतौ यत् ब्रह्म स्फुरति तत् घटाद्युपहितमेव ब्रह्म, न तु शुद्धं ब्रह्म। तर्हि शुद्धं ब्रह्म कुत्र विषयीक्रियते इत्युक्ते तस्मिन् तत्त्वमस्यादि वाक्यजन्यनिर्विकल्पकवृत्त्या एव विषयीक्रियते, निष्प्रकारकवृत्त्या एव विषयीक्रियते, न तु सप्रकारकवृत्त्या। अतः सप्रकारकवृत्तिविषयत्वमेव दृश्यत्वमस्तु। ब्रह्म विहाय अन्यत्र सर्वत्र सप्रकारकवृत्तिविषयत्वमस्ति। एवं ज्ञातव्यं ब्रह्म भिन्नं सर्वं सप्रकारकज्ञानस्यैव विषयः इति नोच्यते अस्माभिः। तत्र चक्षुरादि इन्द्रियेण निष्प्रकारकं ज्ञानं जायतां, यद्यपि सिद्धान्तिनां रीत्या तत्र निष्प्रकारकं ज्ञानं न भवति। चक्षुरादि ज्ञाने कालादीनाम् अवश्यं भानं स्वीक्रियते इति अस्ति, तस्मात् तस्य सर्वस्यापि निष्प्रकारकं ज्ञानं न भवति। परन्तु इदं वक्तुं शक्यते, इदानीं पृथिव्यादिलक्षणं भवति खलु, लक्षणं यदा स्वरूपलक्षणं भवति, स्वरूपलक्षणप्रतिपादकं परं यद्वाक्यं तस्माद् वाक्यात् निर्विकल्पकज्ञानं जायते इति वेदान्तसिद्धान्ते अपि अस्ति। यस्य कस्यापि पदार्थस्य स्वरूपलक्षणं, केवलं ब्रह्मविषयिणी एव निर्विकल्पकवृत्तिः इति तु न, स्वरूपलक्षणं यदा उच्यते स्वरूपलक्षणप्रतिपादकात् वाक्यात् जायमानं ज्ञानं निष्प्रकारकज्ञानम् इति अस्ति। प्रकृष्टप्रकाशश्चन्द्रः इत्यादिस्थले निरूप्यते, चन्द्रस्य स्वरूपं निरूप्यते, तर्हि तत्र स्वरूपमात्रविषयिणी काचन वृत्तिः जायते इत्यस्ति। एवञ्च अन्येषां पदार्थानामपि कदाचित् निष्प्रकारकवृत्तिवेद्यत्वं नास्ति इति न वदामः, परन्तु इदं वदामः ब्रह्मभिन्नं यद्यद्भवतु सर्वमपि सप्रकारकज्ञानेनापि विषयीकर्तुं शक्यते, तत्र सन्देहो नास्ति। शुद्धं ब्रह्म तु सप्रकारकज्ञानेन कदापि विषयीकर्तुं न शक्यते, किन्तु निष्प्रकारकज्ञानस्यैव विषयः। एवञ्च निष्प्रकारकज्ञानस्यैव विषयः इति कः पदार्थः, ब्रह्मैव अस्ति, तस्मात् सप्रकारकज्ञानविषयत्वं दृश्यत्वं, सप्रकारकवृत्तिविषयत्वं दृश्यत्वम् इत्युच्यमाने ब्रह्मणि व्यभिचारो नास्ति, मिथ्यात्वाभाववति ब्रह्मणि कदापि सप्रकारकवृत्तिविषयत्वं नास्ति। अन्यत्र सर्वत्र कदाचित् वा सप्रकारकज्ञानविषयत्वं सम्भाव्यते, विषयत्वयोग्यत्वपर्यन्तं नैव सम्भाव्यते इति कृत्वा न कोऽपि दोषः इति। परन्तु युष्माभिः प्रष्टव्यं, शशशृङ्गादिकं वर्तते खलु असत्, तत् सप्रकारकज्ञानस्य विषयो न भवति वा, निष्प्रकारकज्ञानस्य एव विषयो भवति वा इति शङ्का भवति। असति अति असति व्यभिचारो वारणीयः, मिथ्यात्वाभाववति असति सप्रकारकज्ञानविषयत्वरूपं दृश्यत्वमस्ति। असत् शशशृङ्गम्, इदानीं शशशृङ्गं तुच्छम् इति यदा उच्यते तदा तुच्छत्वप्रकारेण शशशृङ्गं ज्ञायते किल, शशशृङ्गं तुच्छम् इति तुच्छत्वप्रकारेण ज्ञायते इति कृत्वा सप्रकारकवृत्तिविषयत्वरूपो हेतुः तुच्छे अस्ति, मिथ्यात्वञ्च तत्र नास्ति इति कृत्वा तुच्छे व्यभिचारपरिहारः कथम् इति तु शङ्का भवति। तत्र उच्यते प्रकारश्च सोपाख्यः कश्चिद्धर्मः, तेन निष्प्रकारकज्ञानविषयीभूते शुद्धे निरुपाख्यधर्मप्रकारकज्ञानविषयीभूते तुच्छे च न व्यभिचारः इति। उभयत्रापि व्यभिचारो नास्ति, कुतः प्रकारशब्देन सोपाख्यः कश्चन धर्मः उच्यते। कोऽयं सोपाख्यः कश्चन धर्मः नाम? उपाख्या च अग्रे उच्यते, पश्यतु
अभावत्वस्यापि सोपाख्यत्वात् अभावत्व प्रकारक ज्ञान विषयी भूते अभावे न भागा सिद्धि उपाख्या च अस्ति इति प्रतीति विषयत्वादि इत्यन्यत् एवम् अस्ति पंक्ति पंक्ति ही कुत्रचित् भिन्ना इत्यपि भाति पंक्ति ही एवमेव अस्ति वा अस्तु उपाख्या नाम अस्ति इति धी विषयत्वम् इत्यस्ति प्रकारश्च सोपाख्य कश्चन धर्मः उपाख्या नाम अस्ति इति धी विषयत्वम् एवञ्च अस्ति इति धी विषयत्वमेव उपाख्या सोपाख्यत्वं नाम किम् अस्ति इति धी विषयत्व विशिष्टत्वम् एवञ्च सप्रकारकत्वं नाम अस्ति इति धी विषयत्व विशिष्ट कश्चन प्रकारः इत्यर्थः लभ्यते किमस्ति अस्ति इति धी विषयत्व समानाधिकरण प्रकारः प्रकारक ज्ञान विषयत्वम् इति आयाति अस्ति इति धी विषयत्वं समानाधिकरणेन प्रकारे विशेषणं कथं तस्य निवेशः इति ज्ञातव्यम् एवमेव लिखितं प्रकारश्च सोपाख्य कश्चन धर्मः उपाख्या च अस्ति इति धी विषयत्वम् इत्युक्तं तर्हि अस्ति इति धी विषयत्व समानाधिकरण प्रकारता समानाधिकरणः प्रकारः यस्मिन् ज्ञाने तादृशं ज्ञानम् अत्र सप्रकारक ज्ञानं विवक्षितम् इत्यस्ति तर्हि एवं यदा परिष्क्रियते तुच्छे ब्रह्मणि च व्यभिचारो न भवति इत्याशयः यतोहि ब्रह्मणि निष्प्रकारकत्वादेव व्यभिचारो न भवति तुच्छे तुच्छविषयकज्ञाने यद्यपि कश्चित् प्रकारो भवति तुच्छत्वं किमपि प्रकारो भवतु तुच्छत्वं वा कश्चित् प्रकारो भवेत् तुच्छज्ञाने कदाचित् परन्तु तुच्छत्वरूपप्रकारे अस्ति इति धी विषयत्वसामानाधिकरण्यं न लभ्यते यतः तुच्छम् अस्ति इति ज्ञानं नास्ति अतः अस्ति इति ज्ञानविषयत्व सामानाधिकरण्यं तत्र तथैव खलु लिखितं तथैव उपाख्या च अस्ति इति प्रतीति विषयत्वम् इत्युक्तम् अस्ति इति ज्ञानविषयत्वम् इत्युक्तम् अस्ति इति ज्ञानविषयत्वसमानाधिकरणः प्रकारः तुच्छत्वे नास्ति तुच्छत्वं प्रकारो भवतु तुच्छत्वं प्रकारो भवतु परन्तु तद् अस्ति इति धी विषयत्वसमानाधिकरणः प्रकारो न भवति इति कृत्वा तत् तुच्छे व्यभिचारो नास्ति इति आशयः तदेव उक्तं सप्रकारकवृत्तिविषयत्वमेव दृश्यत्वं प्रकारश्च सोपाख्य कश्चित् धर्मः तेन निष्प्रकारकज्ञानविषय विषयीभूते शुद्धे शुद्धे ब्रह्मणि कथमपि व्यभिचारो नास्ति यतः निष्प्रकारकज्ञानस्यैव सः विषयः इति कृत्वा तुच्छे कथं व्यभिचारवारणम् इत्युक्ते निरुपाख्यधर्मप्रकारकज्ञानविषयीभूते तुच्छे च न व्यभिचारः इत्युक्ते निरुपाख्यत्वं तुच्छज्ञाने प्रकारो भवेत् परन्तु तत्र अस्ति इति धी विषयत्वसामानाधिकरण्यं नास्ति इति कृत्वा तत्रापि व्यभिचारो नास्ति तुच्छे च न व्यभिचारः अभावत्वस्यापि सोपाख्यत्वात् अभावत्वप्रकारकज्ञानविषयीभूते अभावे न भागा सिद्धिः अभावः इति कश्चन पदार्थः इति अतिरिक्तपदार्थः इति ये मन्यन्ते तान् प्रति यदा अनुमानप्रयोगः क्रियते तर्हि अभावस्यापि पक्षे निवेशनम् अपेक्षते तस्य मिथ्यात्वं साधनीयम् अभावः अतिरिक्तपदार्थः इति पक्षवादिनः ये भवन्ति नैयायिकाः तान् प्रति यदा मिथ्यात्वं साध्यते तदा अभावस्यापि मिथ्यात्वं साधनीयं तस्य अतिरिक्तपदार्थत्वेन अभ्युपगमात् तस्य पक्षे प्रवेशो भवति तत्र अयं हेतुः न भवति वा इत्युक्ते अवश्यं भवति तत्र उच्यते अभावत्वस्यापि सोपाख्यत्वात् इत्युक्ते अभावत्वं निरुपाख्यो धर्मो न निरुपाख्यो धर्मः सोपाख्यो धर्मः इति किमुच्यते इत्युक्ते यत्र सत्तादात्म्यमस्ति तत् सोपाख्यो धर्मः यत्र सत्तादात्म्यं नास्ति तत् निरुपाख्यो धर्मः इदानीं तुच्छे ये धर्माः तेपि तुच्छा एव भवन्ति इति कृत्वा तत्र कुत्रापि सत्तादात्म्यं नास्ति तुच्छे विद्यमानं तुच्छत्वं तत्रापि सत्तादात्म्यं नास्ति तुच्छेपि सत्तादात्म्यं नास्ति तस्मात्
तत्र सोपाख्याः धर्माः न भवन्ति किन्तु निरुपाख्या एव धर्माः भवन्ति भासन्ते च अभावत्वं तथा न अभावत्वं सोपाख्यो धर्मः अभावस्य अतिरिक्तत्वपक्षे अवश्यम् अभावत्वं सोपाख्यो धर्मः कुतः सत्तादात्म्यं तत्र अस्ति सदिति भासते अभावः अस्ति अभावत्वम् अस्ति इति भासते अतः सोपाख्ये एव धर्मः तस्मात् अभावत्वं निरुपाख्यो धर्मः इति ये चिन्तयन्ति तेषां रीत्यापि अत्र दोषो न आपादयितुं शक्यते इति पङ्क्त्यभिप्रायः अभावत्वस्यापि सोपाख्यत्वात् अभावत्वप्रकारकज्ञानविषयीभूते अभावे न भागासिद्धिः तत्रापि दृश्यत्वहेतुः लभ्यते इति उपाख्या च अस्तीति प्रतीति अस्तीति प्रतीतिविषयत्वादित्यन्यत् एतेन एतावता अस्य निरूपणं जातम् एवञ्च दृश्यत्वं द्वेधा परिष्कृतं शब्दाजन्यवृत्तिविषयत्वम् इत्येकः परिष्कारः सप्रकारकवृत्तिविषयत्वम् इति अपरः परिष्कारः इति जातम् एतेन वृत्तिव्याप्यफलव्याप्यत्वयोः साधारणं व्यवहारप्रयोजकविषयत्वरूपं दृश्यत्वमपि हेतुः इति वृत्तिव्याप्यफलव्याप्यत्वयोः साधारणं तृतीयपक्षः किं नाम दृश्यत्वं किं वृत्तिव्याप्यत्वं वा फलव्याप्यत्वं वा साधारणं वा इति पृष्टं तत्र साधारणम् इत्यस्य द्वेधा व्याख्यानं वृत्तिव्याप्यत्वफलव्याप्यत्व अन्यतरत्ववत्त्वम् इति अथवा एवं व्याख्यानं सिद्धिकारैः किं कृतं वृत्तिव्याप्यत्वफलव्याप्यत्वयोः साधारणं नाम व्यवहारप्रयोजकविषयत्वम् इति तत्र ज्ञानं व्यवहारप्रयोजकं वृत्तिरपि व्यवहारप्रयोजिका चैतन्यमपि व्यवहारप्रयोजकं तर्हि व्यवहारप्रयोजकत्वं कुत्र अस्ति वृत्तावप्यस्ति चैतन्येऽप्यस्ति तस्मात् व्यवहारप्रयोजकत्वेन रूपेण वृत्तिचैतन्ययोः अनुगमं कृत्वा व्यवहारप्रयोजकविषयत्वम् इति हेतुः स्थापितः व्यवहारप्रयोजकम् इत्यनेन चैतन्यं वा स्वीक्रियतां वृत्तिर्वा स्वीक्रियताम् उभयोरनुगमकृतः व्यवहारप्रयोजकत्वेन रूपेण एवञ्च व्यवहारप्रयोजकविषयत्वं दृश्यत्वम् इत्यस्तु अयमपि हेतुः तर्हि ब्रह्मणि तुच्छे च व्यभिचारो भवति वा इत्युक्ते पूर्वोक्तरीत्या एव परिष्कर्तव्यं ब्रह्मणि तुच्छे च व्यभिचारपरिहारस्य उक्तत्वात् इति किमपि मास्तु सत्तादात्म्यम् इत्येकं दलं निवेशतां पर्याप्तं कालसम्बन्धित्वम् इति किमपि निवेशतां ब्रह्मणि तुच्छे च व्यभिचारवारणाय अनेकानि दलानि अस्माकं सविधे सज्जीकृत्य स्थापितानि वर्तन्ते कोऽपि क्लेशो नास्ति एकं नास्ति चेत् अन्यद्दीयते एवं व्यवहारप्रयोजकविषयत्वरूपं दृश्यत्वमपि हेतुः ब्रह्मणि तुच्छे च व्यभिचारपरिहाराय परिहारस्य उक्तत्वात् यद्वा दृश्यत्वं चिद्विषयत्वम् इति चिद्विषयत्वम् अयं कः कल्पः चतुर्थः कल्पः द्वितीयकल्पस्तु त्यज्यते तस्मात् तत्र विचारो मास्तु वृत्तिव्याप्यत्वं फलव्याप्यत्वम् उभयसाधारणं कदाचित् कथञ्चित् चिद्विषयत्वम् इत्यासीत् तत्र चिद्विषयत्वम् इत्येव हेतुः कदाचित् कथञ्चित् इत्येतत् सर्वं हेतुस्वरूपे प्रविष्टं न तदुच्यते यद्वा दृश्यत्वं चिद्विषयत्वं सम्यगेव अस्ति तच्च यथा कथञ्चित् चित्सम्बन्धित्वरूपं हेतुः चिद्विषयत्वं नाम किं केवलं विषयत्वम् इत्येव मास्तु यथा कथञ्चित् चित्सम्बन्धित्वं यः कोऽपि सम्बन्धः भवता स्वीक्रियतां यथा कथञ्चित् चित्सम्बन्धित्वं हेतुः यथा कथञ्चित् चित्सम्बन्धित्वं सर्वस्यापि अन्यस्य भवति द्वयोरेव न भवति चितः असतः चिति चित्सम्बन्धो नास्ति सम्बन्धस्तु सम्बन्धो वक्तव्यश्चेत् स्वल्पो भेदः वक्तव्यः अत्यन्ताभेदः नैयायिकैः सम्बन्धः इत्युच्यते अस्माभिः सम्बन्धः इति नोच्यते अत्यन्ताभेदस्तु न सम्बन्धः कपाले तादात्म्येन कपालमस्ति एतादृशसम्बन्धः नोच्यते अत्यन्तैक्यम् अत्यन्तैक्यस्य सम्बन्धत्वं नाङ्गीक्रियते एवञ्च सम्बन्धः इति उच्यमाने स्वल्पो भेदः अपेक्षते एवञ्च यथा कथञ्चित् चित्सम्बन्धित्वं हेतुः क्रियते च
चित्संबंधित्वम् इत्येव यथा कथञ्चित् इति बोधनाय उच्यते तावदेव चित्संबंधित्वम् इत्यर्थः। चित्संबंधित्वं चिति नास्ति अत्यन्त अभिन्नत्वात्, असत्यपि नास्ति असत्त्वादेव, सदसतो सम्बन्धाभावात् असत्यपि चित्संबंधित्वं नास्ति, कथञ्चिदपि चित्संबंधित्वं नास्ति, अतः उभयत्रापि व्यभिचारो नास्ति। अन्यत्र सर्वत्र परोक्षं नित्यपरोक्षं यत्किमपि भवतु, जडं सर्वत्र गुणं गुणः द्रव्यं क्रिया यत्किमपि भवतु पदार्थः यथा कथञ्चित् चित्संबन्धित्वमस्ति इति कृत्वा सर्वत्र पक्षीभूतेषु इदम् अयं हेतुः आगच्छति, दोषो नास्ति। सरलं दृश्यत्वं चिद्विषयत्वं तच्च यथा कथञ्चित् चित्संबन्धित्वरूपं हेतुः तच्च न चैतन्ये, चिति नास्ति चित्संबन्धित्वं, कुतः अभेदे भेदनान्तरीयकस्य सम्बन्धस्य अभावात्। सम्बन्धो नाम भेदनान्तरीयकः, भेदनान्तरीयको नाम कोऽर्थः, भेदं विना निरूपयितुं न शक्यते इत्यर्थः। भेदमन्तरा न भवति, यत् यदन्तरा न भवति तत् नान्तरीयक तन्नान्तरीयकम् इत्युच्यते, अवर्जनीयः इत्यर्थः। सम्बन्धो वक्तव्यश्चेत् भेदः अवर्जनीयः, अवश्यं भेदः अपेक्षते। तदेव उक्तम् अभेदे सति, यतः चितः चैतन्ये अभेदः खलु भवति, तस्मात् अभेदे भेदनान्तरीयकस्य सम्बन्धस्य अभावात्। सम्बन्धस्तु भेदनान्तरीयकः, अतः चैतन्यस्य चैतन्येन सह सम्बन्धो न सम्भवति, न वक्तुं शक्यते, अतः न व्यभिचारः। तुच्छेचन्न व्यभिचार तुच्छेच व्यभिचारः परिहरणीयः। एवमेव यद्वा अग्रे यद्वा स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिरूपं दृश्यत्वं हेतुः, स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिः दृश्यत्वं, पञ्चमः कल्पः। स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिः दृश्यत्वम् इत्युक्तम्। एवम् उच्यमाने पूर्वपक्षिणा कः दोषः उक्तः? सिद्धान्ती इत्थं किं मत्वा इमं हेतुं तत्र प्रदर्शितवान् इत्युक्ते, ब्रह्मणस्तु व्यवहारे ब्रह्मापेक्षया अन्या संविद नापेक्षते खलु, अन्यस्य सर्वस्यापि व्यवहारे स्वापेक्षया अन्या संवित् अपेक्षते, संवित् नाम ज्ञानं। ब्रह्मणस्तु व्यवहारे स्वव्यवहारे इत्यनेन स्वपदेन ब्रह्मणः ग्रहणे स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिः नास्ति, तस्मात् ब्रह्मणि व्यभिचारो न भवति इति मत्वा सिद्धान्तिना अयं हेतुः प्रदर्शनीयः। पूर्वपक्षिणा च कथं खण्डितः आसीत्? तथा न, ब्रह्मणोऽपि विशिष्टरूपेण व्यवहारे स्वातिरिक्तसंविदपेक्षा अस्ति, कथमस्ति? नियमेन अस्ति इत्युक्तम्। ब्रह्मणोऽपि जगत्कारणत्वविशिष्टरूपेण अद्वितीयत्वविशिष्टरूपेण व्यवहारे श्रुत्यादिजन्या वृत्त्यादिरूपा संवित् वृत्तिप्रतिफलितचैतन्यरूपा वा संवित् अपेक्षते, तर्हि स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा अस्ति इति कृत्वा मिथ्यात्वाभाववति ब्रह्मणि व्यभिचारः इति पूर्वपक्षिणा उक्तम्। संवित्शब्देन इदानीं सिद्धान्ती वदति, यद्वा स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिरूपं दृश्यत्वं हेतुः, संवित्शब्देन विषयाभिव्यक्तं वा वृत्त्यभिव्यक्तं वा शुद्धं वा चैतन्यमात्रमभिप्रेतम् इति। संवित् इत्यनेन किमुच्यते? संवित् इत्युक्ते चैतन्यम् अभिप्रेतं, तावदेव चैतन्यरूपं ज्ञानम् अभिप्रेतं, तत् विषयाभिव्यक्तचैतन्यं विषयस्य प्रकाशकम् इति भवतु, वृत्त्यभिव्यक्तं चैतन्यं विषयस्य प्रकाशकं यत्किमपि भवतु, चिन्ता नास्ति, विषयाभिव्यक्तं वा वृत्त्यभिव्यक्तं वा शुद्धमेव वा कुत्रापि न अभिव्यक्तं शुद्धं चैतन्यम् इति वा स्वीक्रियतां, सर्वसाधारणं चैतन्यत्वेन रूपेण अत्र हेतुः निवेश्यते। स्वव्यवहारे स्वातिरिक्तसंवित् इत्यनेन चैतन्यं गृह्यते, तावदेव चैतन्यात्मकं ज्ञानं गृह्यते। तथा च घटादौ नित्यादीन्द्रिये साक्षिभास्ये च सर्वोऽपि व्यवहारः स्वातिरिक्तसंवित्सापेक्ष इति न आसीत् न असिद्धिः। घटादौ भागासिद्धिर्न भवति, घटादयः पक्षीभूताः, तत्र भागासिद्धिर्भवति वा
हेतुः न भवति इति स्थितिरस्ति वा नास्ति कुतः सर्वत्र घटादीनां व्यवहारे यदि वा घटादि विषयावच्छिन्न संविदपेक्षते चैतन्यं संबंधः अपेक्षते अथवा वृत्त्यवच्छिन्न संविदपेक्षते किमपि प्रक्रिया भेदेन संविदपेक्षते एव घटादौ एवं नित्या अतीन्द्रिये गुरुत्वादौ तत्रापि अपेक्षते तत्र विषयावच्छेदेन अभिव्यक्त संविद यद्यपि न भवति तथापि वृत्त्यभिव्यक्त संविद अस्ति अतीन्द्रियस्थले अतीन्द्रियज्ञानं परोक्षज्ञानं परोक्षज्ञानस्थले संवित् नास्ति इति न वृत्त्यभिव्यक्त संवित् नास्ति इत्यपि न किं नास्ति विषयदेशगत वृत्त्यभिव्यक्त संवित् नास्ति वृत्तिस्तु विषयदेशं न गच्छति तावदेव अन्तरेव धी समुल्लासात् इति लिखितं विवरणे अन्तरेव वृत्तिर्भवति तत्र चैतन्याभिव्यक्तिश्च अस्ति एवञ्च वृत्तिः चैतन्याभिव्यक्तिः इति एतद्वयं विना तत्र विषयभानं नास्ति सुखादिस्थले केचन वृत्तिं नाङ्गीकुर्वन्ति तत्रापि सुखस्यैव स्वयम् अन्तःकरणवृत्तिरूपत्वात् तत्रैव चैतन्याभिव्यक्तिर्भवतु इति कश्चित् पक्षः अस्ति सर्वथापि चैतन्याभिव्यक्तिस्तु अपेक्षते विषयप्रतीत् चैतन्यातिरिक्तस्य सर्वस्यापि विषयस्य प्रतीत्यर्थं यथा कथञ्चित् चैतन्याभिव्यक्तिरपेक्षते विषये वा वृत्तौ वा कथञ्चित् अपेक्षते एव तस्मात् घटादौ नित्यातीन्द्रिये साक्षिभाष्ये च वस्तुनि साक्षिभाष्ये शुक्तिरूप्य सुखादौ वृत्तिरेव नास्ति इति उच्यते कैश्चित् परिभाषाकारेस्तु वृत्तिरस्ति प्रमाणजन्यवृत्तिर्नास्ति इत्येव भेदः इति परिभाषाकाराणां प्रीतिः अन्यत्र कुत्रचित् वृत्तिरेव मास्तु इत्यपि पक्षः उक्तः सिद्धान्तलयसङ्ग्रहे अपि निरूपितः सर्वथापि चैतन्यसम्बन्धः अपेक्षते तस्मात् सर्वोऽपि व्यवहारः स्वातिरिक्तसंविदपेक्षः संवित् सापेक्षः इति कृत्वा तत्र असिद्धिर्नास्ति व्यवहारशब्देन किं गृह्यते व्यवहारश्च स्फुरण अभिवदनादिसाधारणः व्यवहारशब्देन केवलं ज्ञानजनकशब्दप्रयोगो व्यवहारः इत्येतावन्मात्रं न व्यवहारशब्देन चतुर्विधः व्यवहारः गृह्यते इत्यस्ति स्फुरणम् अभिवदनम् उपादानम् अर्थक्रिया इति चतुर्धा व्यवहारः स्फुरणं नाम प्रकाशः वस्तुप्रकाश एव एकः व्यवहारः अभिवदनम् अभिवदनं नाम ज्ञानजनकशब्दप्रयोगः सोऽपि व्यवहारः ज्ञानजनकशब्दप्रयोगः अभिवदनम् उपादानम् इत्युक्ते तद् विषयकग्रहण आदानप्रदानादिकं वस्तुविषयक आदानं स्वीकारः अथवा त्यागः अथवा उपेक्षा एतत्त्रयं उपादानम् इत्यनेन उपलक्ष्यते अनन्तरम् अर्थक्रिया इत्युक्ते तत् स्वीकृत्य किञ्चित् अन्यत् करोति खलु तदुपयुज्य अन्यत् किञ्चित् क्रियते इयम् अर्थक्रिया एतत् सर्वमपि व्यवहारशब्देन ग्राह्यं कुत्र स्वव्यवहारे स्वातिरिक्तसंविदपेक्षा नियतिः इत्यत्र स्वरूपघटकः यः व्यवहारशब्दः तस्य एतत् सर्वसाधारणव्यवहारः व्यवहारमात्रं तत्र गृह्यते किमर्थं तथा उक्तम् इत्युक्ते व्यवहारश्च स्फुरण अभिवदनादिसाधारणः तत्र ब्रह्मणः स्फुरणरूपे व्यवहारे नित्यसिद्धे स्वातिरिक्तसंविदपेक्षा नास्ति इति नियतिपदेन व्यभिचारवारणम् इति कोऽर्थः एकं तु पूर्वपक्षिणा उक्तम् अङ्गीकर्तव्यं ब्रह्मविषयको यद् योयः व्यवहारः तदर्थं किञ्चित् संविदन्तरापेक्षा नास्ति इति वक्तुं न शक्यते यतोहि ब्रह्म अद्वितीयम् इति व्यवहर्तव्यं खलु ब्रह्म अद्वितीयम् इति व्यवहाराय अद्वितीयत्वप्रतिपादकश्रुतिवाक्यजन्यवृत्त्यभिव्यक्तचैतन्यमपेक्षते खलु तद्विना ब्रह्म अद्वितीयम् इति व्यवहारः सिद्ध्यति वा न भवति एवमेव ब्रह्म जगत्कारणम् इति व्यवहाराय ब्रह्मणो जगत्कारणत्वप्रतिपादकश्रुतिवाक्यजन्यवृत्त्यभिव्यक्तसंविदपेक्षते इति कृत्वा तत् संवित् नाम चैतन्यं तद् ब्रह्मैव खलु इति प्रष्टुं शक्यते तथापि वृत्त्यभिव्यक्तत्वेन रूपेण औपाधिकभेदः आगतः नास्ति इति वक्तुं न शक्यते एवञ्च औपाधिकभेदमादाय स्वातिरिक्तमेव भवति तत् ब्रह्मणः व्यवहारे स्वातिरिक्तसंवित् अपेक्षा अस्ति इति अङ्गीकर्तव्यम् एतादृशव्यवहारे
एतादृश व्यवहारे तत्तत् प्रतिपादक वाक्यं वा यत्किमपि यत् प्रमाणं तत् प्रतिपादकं ब्रह्मणः सत्यत्व साधकं एकं अनुमानं प्रयुक्तमिति मन्यताम्। इदानीम् अनुमानजन्य वृत्त्यभिव्यक्त चैतन्यम् अपेक्षया ब्रह्म सत्यम् इति व्यवहारः सिद्ध्यति न भवति इति न। एवञ्च ब्रह्मणोपि किञ्चित् विशिष्टरूपेण व्यवहाराय स्वातिरिक्त संविदपेक्षा अस्ति अङ्गीकुर्मः। स्वातिरिक्त संविद इत्युक्ते अत्यन्तभिन्नं किञ्चित् संविद् नास्ति भवतु, तथापि भिन्नाभिन्नं संविद् वर्तते। औपाधिकभेदं स्वीकुर्मः, स्वीकुर्मश्चेत् वृत्त्यभिव्यक्तचैतन्यम् औपाधिकभेदभिन्नमेव भवति ब्रह्मणः सकाशादिति कृत्वा तदपेक्षैव अयं व्यवहारो भवति। तस्मात् ब्रह्मणोपि स्वातिरिक्तसंविदपेक्षा अस्ति किल इति पूर्वपक्षिणा पृष्टं। सिद्धान्तिना किमुच्यते इदानीम्? अस्ति, परन्तु ब्रह्मगोचर यावद्व्यवहारे स्वातिरिक्तसंविदपेक्षा अस्ति वा? नास्ति। तदर्थं व्यवहारः अनेकविधो वर्तते भोः इत्युक्तं। स्फुरणम्, अभिवदनम् इत्यादि अनेकविधाः व्यवहाराः लोके भवन्ति। स्फुरणमपि व्यवहारः, स्फुरणरूपव्यवहाराय अतिरिक्ता संविद् नापेक्षते। ब्रह्मणः स्फुरणाय संविदन्तरं नापेक्षते इत्यर्थः। ब्रह्मणः स्फुरणाय संविदन्तरम् अपेक्षते वा? नापेक्षते। ब्रह्मणः अद्वितीयत्वेन रूपेण निरूपणाय खलु संविदन्तरम् अपेक्षते, स्फुरणाय अपेक्षते वा? नापेक्षते। तस्मात् एवम् अनेकेषु व्यवहारेषु सत्सु ब्रह्मगोचर यावद्व्यवहारे संविदन्तरापेक्षा नास्ति। घटादिगोचर यावद्व्यवहारेपि संविदन्तरापेक्षा अस्ति। घटस्य स्फुरणायापि संविदन्तरम् अपेक्षते, अन्यत्तु वक्तव्यमेव नास्ति। एवञ्च जातं ब्रह्मणः स्फुरणरूपे व्यवहारे नित्यसिद्धे, नित्यसिद्धः सः स्वप्रकाशत्वेन नित्यसिद्धत्वात् स्फुरणरूपव्यवहारः संविदन्तरं नापेक्षते। किं वृत्त्यभिव्यक्तचैतन्यमपि नापेक्षते, किमपि नापेक्षते। नित्यसिद्धे स्वातिरिक्तसंविदपेक्षा नास्ति इति नियतिपदेन व्यभिचारवारणम्। अत एव नियतिपदं सार्थकं भवति। नियमेन स्वगोचर यावद्व्यवहारे नियमेन संविदन्तरापेक्षत्वम् इति यदा उच्यते तदा ब्रह्मणि नास्ति, अन्यत्र सर्वत्र अस्ति। स्वगोचर यावद्व्यवहारे स्वातिरिक्तसंविदपेक्षायां पर्यवसानात्, एवञ्च हेतोस्वरूपं कथमस्ति? स्वगोचर यावद्व्यवहारे स्वातिरिक्तसंविदपेक्षत्वं दृश्यत्वं, स्वगोचर यावद्व्यवहारे स्वातिरिक्तसंविदपेक्षत्वं दृश्यत्वं। स्वपदेन घटस्य ग्रहणे घटगोचर यावद्व्यवहारे संविदन्तरापेक्षत्वम् अस्ति इति कृत्वा घटादौ पक्षीभूते घटादौ हेतोः वृत्तित्वं निरूपयितुं शक्यते। स्वपदेन ब्रह्मणः ग्रहणे तत्र समन्वयो न भवति। स्वगोचर यावद्व्यवहारे यावद्व्यवहार अन्तर्गतः स्फुरणरूपो व्यवहारः, तत्र तु संविदन्तरापेक्षा नास्ति। तस्मात् हेतुः अमिथ्याभूते ब्रह्मणि नागच्छति, असत्यपि नागच्छति, असत्यपि नागच्छति। तत्रैव उभयत्रैव अस्माभिः जागरूकता कर्तव्या। ब्रह्मणि हेतुः गच्छति वा असति गच्छति वा इति। असत्यपि असद्गोचर यावद्व्यवहारे संविदपेक्षा नास्ति, वृत्तिमात्रम् अपेक्षते। यतः संवित् किं कुर्यात् तत्र प्रकाशयेत् तथा नास्ति। संवित् संविधि अध्यस्तमेव प्रकाशयति, एवं खलु? चैतन्यं चैतन्यप्रकाशो नाम चैतन्ये अध्यस्तस्यैव चैतन्येन प्रकाशः। असतस्तु चैतन्य अध्यासः अस्ति वा? नास्ति, सत्तादात्म्यादिकं नास्ति। तस्मात् असतप्रकाशस्तु असतप्रकाश एव न, शब्दव्यवहारमात्रं तावदेव खलु। तदर्थं शब्दव्यवहाराय शब्दवृत्तिः काचन अपेक्षते चेत् उच्यतां तावदेव। विकल्पवृत्तिः शक्तिर्वा लक्षणा वा न, तन्नास्ति एव। शब्दप्रयोगे सति काचन वृत्तिर्जायते इति अन्ततो गत्वा स्वीक्रियते तावदेव। तत्र चैतन्यसम्बन्धस्तु नास्ति। अतः असद्गोचर यावद्व्यवहारेपि संविदन्तरापेक्षा नास्ति, नास्ति एव। विकल्पवृत्तेरेव अपेक्षा, अन्यस्य कस्यापि अपेक्षा नास्ति। असद्गोचरव्यवहारः अपेक्षते वा? तर्हि तत्र वस्तुगत्या इदमपि ज्ञातव्यम्। असद्गोचरव्यवहारो नाम एक एव व्यवहारः, शब्दप्रयोगः, अन्यः कोऽपि व्यवहारो नास्ति। उपादानम्, अर्थक्रिया, स्फुरणम् इत्यादि व्यवहारः असद्गोचरः व्यवहारो नास्ति एव। केवलं शब्दप्रयोगरूपो व्यवहारो वर्तते, तदर्थं शब्दमात्रं पर्याप्तम्।
अन्यत् किमपि नापेक्षते, चैतन्यस्य अपेक्षा नास्ति, अतः असत्यपि न व्यभिचारः। अद्य समापयितुं न शक्यते, तस्मात् अत्रैव विरमामि, श्वः समापयिष्यामः। श्वः इदं समाप्य अग्रेपि जडत्वहेतुः निरूपणीयः अस्ति, समयो जातः इति एतावता उपसंह्रियते। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।